व्यास उवाच ब्रह्मलोकादूर्ध्वभागे सर्वलोकोऽस्ति यः श्रुतः मणिद्वीपः स एवास्ति यत्र देवी विराजते सर्वस्मादधिको यस्मात् सर्वलोकस्ततः स्मृतः पुरा पराम्बयैवायम् कल्पितो मनसेच्छया सर्वादौ निजवासार्थम् प्रकृत्या मूलभूतया कैलासादधिको लोको वैकुण्ठादपि चोत्तमः गोलोकादपि सर्वस्मात् सर्वलोकोऽधिकः स्मृतः न तत्समम् त्रिलोक्याम् तु सुन्दरम् विद्यते क्वचित् क्षत्रीभूतम् त्रिजगतो भवसन्तापनाशकम् छायाभूतम् तदेवास्ति ब्रह्माण्डानाम् तु सत्तमा बहुलोचन विस्तीर्णो गम्भीरस्तावदेव हि मणिद्वीपस्य परितो वर्तते तु सुधोदधिः मरुत्सङ्घट्टनोत्कीर्ण तरङ्गशतसङ्कुलः रत्नाच्चवालुकायुक्तो झषशङ्खसमाकुलः वीचिसङ्घर्षसञ्जात लहरीकणशीतलः नानाध्वजसमायुक्त नानापोतगतागतैः विराजमानः परितस्तीररत्नद्रुमो महान् तदुत्तरमयो धातु निर्मितो गगने ततः सप्तयोजन विस्तीर्णः प्राकारो वर्तते महान् नानाशस्त्रप्रहरणा नानायुद्धविशारदाः रक्षकानि वसन्त्यत्र मोदमानाः समन्ततः चतुर्द्वारसमायुक्तो द्वारपालशतान्वितः नानागणैः परिवृतो देवी भक्तियुतैर्नृप दर्शनार्थम् समायान्ति ये देवा जगदीशितुः तेषाम् गणा वसन्त्यत्र वाहनानि च तत्र हि विमानशतसङ्घर्ष घण्टास्वानसमाकुलः हयहेषाखुराघात बधिरीकृतदिङ्मुखः गणैः किल किलारावैर्वेत्रवस्त्रैश्च ताडिताः सेवका देवसङ्घानाम् भ्राजन्ते तत्र भूमिप तस्मिन् कोलाहले राजन् न शब्दः केनचित् क्वचित् कस्यचित् श्रूयतेऽत्यन्त नानाध्वनिसमाकुले पदे पदे मिष्टवारि परिपूर्णसरांसि च वाटिका विविधा राजन् रत्नद्रुमविराजिताः तदुत्तरम् महासार धातु निर्मितमण्डलः सालोपरो महानस्ति गगनस्पर्शि यच्छिरः तेजसा स्याच्छतगुणः ऊर्वशालादयम् परः गोपुरद्वारसहितो बहुवृक्षसमन्वितः या वृक्षजातयः सन्ति सर्वास्तास्तत्र सन्ति च निरन्तरम् पुष्पयुताः सदा फलसमन्विताः नवपल्लवसंयुक्ताः परसौरभसङ्कुलाः पनसावकुलालोध्राः कर्णिकाराश्च शिंशुपाः देवदारुकाञ्चनारा आम्राश्चैव सुमेरवः लिकुचा हिङ्गुलाश्चैला लवङ्गाः कट्नलासथा पाटलामुचुकुन्दाश्च फलिन्यो जघने फलाः तालास्तमालाः सालाश्च कङ्कोलानागभद्रकाः पुन्नागाः पीलवः साल्व कावै कर्पूरशाखिनः अश्वकर्णाः हस्तिकर्णा तालपर्णाश्च दाडिमाः गणिकाबन्धुजीवाश्च जम्बीराश्च कुरण्डकाः चाम्पेयाबन्धुजीवाश्च तथा वैकनकद्रुमाः कालागुरुद्रुमाश्चैव
तथा चन्दनपादपाः खर्जूरायूथिकास्ताल वर्ण्यश्चैव तथैक्ष्यवः क्षीरवृक्षाश्च खदिराश्चिञ्चाभिल्लातकास्तथा रुचकाः कुटजा वृक्षा बिल्ववृक्षास्तथैव च तुलसीनां वनान्येवं मल्लिकानां तथैव च इत्यादितरुजातीनां वनान्युपवनानि च नानावापीशतैर्युक्तान् एवं सन्ति धराधिप कोकिलारावसंयुक्ता गुञ्जभ्रमरभूषिताः निर्यासस्राविणः सर्वे स्निग्धच्छायास्तरोत्तमाः नाना ऋतुभवा वृक्षा नानापक्षिसमाकुलाः नानारसस्राविणीभिर्नदीभिरतिशोभिताः पारावतशुकव्रात सारिकापक्षमारुतैः हंसपक्षसमुद्भूत वातव्रातैश्चलद्रुमम् सुगन्धग्राहि पवन पूरितं तद्वनोत्तमम् सहितं हरिणीयूथैर्दावमानैरितस्ततः नृत्यद्भिर्हि कदम्बस्य केकारावैः सुखप्रदैः नादितं तद्वनं दिव्यं मधुस्राविसमन्ततः कांस्यसालादुत्तरे तु ताम्रसालः प्रकीर्तितः चतुरस्रसमाकार उन्नत्या सप्तयोजनः द्वयोस्तु सालयोर्मध्ये सम्प्रोक्ता कल्पवाटिका येषां तरूणां पुष्पाणि काञ्चनाभानि भूमिप पत्राणि काञ्चनाभानि रत्नबीजफलानि च दशयोजनगन्धो हि प्रसर्पति समन्ततः तद्वनं रक्षितं राजन् वसन्तेन तुनानिशम् पुष्पसिंहासनासीनः पुष्पच्छत्रविराजितः पुष्पभूषाभूषितश्च पुष्पासमविघूर्णितः मधुश्रीर्माधवश्रीश्च द्वे भार्ये तस्य सम्मते क्रीडतस्मेन वदने सुमस्तबककन्दुकैः अतीवरम्यं विपिनं मधुस्राविसमन्ततः दशयोजनपर्यन्तं कुसुमायोदवायुना पूतं दिव्यगन्धैर्वैः साङ्गणैर्गानलोलुपैः शोभितं तद्वनं दिव्यं मत्तकोकिलनादितं वसन्तलक्ष्मी संयुक्तं कामिकामप्रवर्धनम् ताम्रसालादुत्तरत्र सीससालः प्रकीर्तितः समुच्छ्राय स्मृतोऽप्यस्य सप्तयोजनसङ्ख्यया सन्तानवाटिका मध्ये सालयोस्तु द्वयो नृप दशयोजनगन्धस्तु प्रसूनानां समं ततः हिरण्याभानि कुसुमान् न्युत्फलानि निरन्तरम् अमृतद्रवसंयुक्त फलानि मधुराणि च ग्रीष्मर्तुर्नायकस्तस्या वाटिकाय नृपोत्तमा शुक्रश्रीश्च शुचिश्रीश्च वेभार्ये जनसम्मते सन्तापत्रस्तलोकास्तु वृक्षमूलेषु संस्थिताः नानासिद्धैः परिवृतो नानादेवैः समन्वितः विलासिनीनां वृन्दैस्तु चन्दनद्रवपङ्किलैः पुष्पमालाभूषितैस्तु तालवृन्तकराम्बुजैः सीससालादुत्तरत्राभ्यारकूटमयः शुभः प्राकारो वर्तते राजन् मुनियोजनदैर्घ्यवान् हरिचन्दनवृक्षाणां वाटे मध्ये तयोः स्मृता सालयोरधिनाथस्तु वर्षतुर्मेघवाहनः विद्युत्पिङ्गलनेत्रश्च जीमूतकवचस्मृतः वज्रनिर्घोषमुखरश्चेन्द्रधन्वा समन्ततः सहस्रशो वारिधारा मुञ्चन्नास्ते गणाग्रतः
नभश्रीश्च नभस्य श्रीः स्वरस्यारस्य मालिनी अम्बादुलानि रत्निश्च भ्रमन्ति मेघयन्तिका वर्षयन्ती चिपुणिका वारिधारा च सम्मताः वर्षर्तोर्द्वादश प्रोक्ताः शक्तयो मदविह्वलाः नवपल्लववृक्षाश्च नवीनलतिकान्विताः हरितानि तृणान्येव वेष्टितायैर्ध्वराखिला नदीनदप्रवाहश्च प्रवहन्ति च वेगतः सरांसि कलुषाम्बूनि रागिचित्तसमानि च वसन्ति देवाः सिद्धाश्च ये देवी कर्मकारिणः वापीकूपतटाकाश्च ये देव्यर्थे समर्पिताः ते गणानि वसन्त्यत्र सविलासाश्च साङ्गनाः आरकूटमयादग्रे सप्तयोजनदैर्घ्यवान् पञ्चलोहात्मकः सालो मध्ये मन्दारवाटिका नानापुष्पलताकीर्ण नानापल्लवशोभिता अधिष्ठातात्र सम्प्रोक्तः शरद्धृतुरनामयः इशलक्ष्मीरूर्जलक्ष्मीर्द्वे भार्येतस्य सम्मते नानासिद्धा वसन्त्यत्र साङ्गनाः सपरिच्छदाः पञ्चलोहमयादग्रे सप्तयोजनदैर्घ्यवान् दीप्यमानो महाशृङ्गैर्वर्तते रौप्यसालकः पारिजाताटवी मध्ये प्रसूनस्तबकान्वित दशयोजनगन्धीनि कुसुमानि समन्ततः मोदयन्ति गणाः सर्वान् ये देवी कर्मकारिणः तत्राधिनाथः सम्प्रोक्तो हेमन्तर्तुर्महोज्ज्वलः सगुणः सायुधः सर्वान् रागिणो रञ्जयन् नृप सहस्रीश्च सहस्य श्रीर्द्वे भार्येतस्य सम्मते वसन्ति तत्र सिद्धाश्च ये देवी व्रतकारिणः रौप्यसालमयादग्रे सप्तयोजनदैर्घ्यवान् सौवर्णसालः सम्प्रोक्तस्तप्तहाटककल्पितः मध्ये कदम्बवाटी तु पुष्पपल्लवशोभिता कदम्बमदिराधाराः प्रवर्तन्ते सहस्रशः याभिर्निपीताभिर्निजानन्दोऽनुभूयते तत्राधिनाथः सम्प्रोक्तः चैशिरर्तुर्महोदयः तपश्रीश्च तपस्य श्रीर्द्वे भार्येतस्य सम्मते मोदमानः सहिताभ्याम् वर्तते शिशिराकृतिः नानाविलाससंयुक्तो नानागणसमाकृतः निवसन्ति महासिद्धा ये देवी दानकारिणः नानाभोगसमुत्पन्न महानन्दसमन्विताः साङ्गनाः परिवारैस्तु सङ्घषः परिवारिताः स्वर्णसालमजादग्रे मुनियोजनदैर्घ्यवान् पुष्परागमयः सालः कुङ्कुमारुणविग्रहः पुष्परागमयी भूमिर्वनान्युपवनानि च रत्नवृक्षालबालाश्च पुष्परागमया स्मृताः प्राकारो यस्य रत्नस्य तद्रत्नरचिताद्रुमाः वनभूः पक्षिणश्चैव रत्नवर्णजलानि च मण्टपामण्टपस्तम्भाः सरांसि कमलानि च प्राकारे तत यद्यस्यात् तत्सर्वम् तत्समम् भवेत् परिभाषेयमुद्दिष्ट रत्नशालादिषु प्रभो तेजसा स्याल्लक्षगुणः पूर्वसालात्परो नृप दिक्पालानि वसन्त्यत्र प्रतिब्रह्माण्डवर्तिनाम् दिक्पालानाम् समष्ट्यात्म रूपा स्फूर्जद्वरायुधाः पूर्वाशायाम् समुत्तुङ्ग शृङ्गापूरमरावती नानोपवन संयुक्त महेन्द्रस्तत्र राजते स्वर्गशोभा च या स्वर्गे यावती स्यात् ततोऽधिका
समिष्टिशतनेत्रस्य सहस्रगुणतः स्मृत ऐरावतसमारूढो वज्रहस्तः प्रतापवान् देवसेना परिवृतो राजतेऽत्र शतक्रतुः देवाङ्गनागणयुत शची तत्र विराजते वह्निकोणे वह्निपुरी वह्निपूः सदृशी नृप स्वाहा स्वधा समायुक्ता वह्निस्तत्र विराजते निजवाहनभूषाढ्यो निजदेवगणैर्वृतः याम्याशायां यवपुरी तत्र दण्डधरो महान् स्वभटैर्वेष्टितो राजन् चित्रगुप्तपुरोगमैः निजशक्तियुतो भास्वत्तनयोऽस्ति यमो महान् नैऋत्यां दिशि राक्षस्यां राक्षसैः परिवारितः खड्गधारी स्फुरन्नास्ते निर्वृतिर्निजशक्तियुक् वारुण्यां वरुणो राजा पाशधारी प्रतापवान् महाझषसमारूढो वारुणी मधुविह्वलः निजशक्तिसमायुक्तो निजयादो गणान्वितः समास्ते वारुणे लोके वरुणानीरताकुलः वायुकोणे वायुलोको वायुस्तत्राधितिष्ठति वायुसाधनसंसिद्ध योगिभिः परिवारितः ध्वजहस्तो विशालाक्षो मृगवाहनसंस्थितः मरुद्गणैः परिवृतो निजशक्तिसमन्वितः उत्तरस्यां दिशि महान् यक्षलोकोऽस्ति भूमिप यक्षाधिराजस्तत्रास्ते वृद्धिबुद्ध्यादिशक्तिभिः नवभिर्निधिभिर्युक्तस्तुन्द्युलोधननायकः मणिभद्रः पूर्णभद्रो मणिमान् मणिकन्धरः मणिभूषो मणिस्रग्वी मणिकार्मुकधारकः इत्यादि यक्षसेनानी सहितो निजशक्तियुक् ईशानकोणे सम्प्रोक्तो रुद्रलोको महत्तरः अनर्घ्यरत्नखचितो यत्र रुद्रोऽधिदैवतम् मन्युमान् दीप्तनयनो बद्धपृष्ठमहेषुभिः स्फूर्जद्धनुर्वामहस्तोऽधिज्यधन्वभिरावृतः स्वसमानैरसङ्ख्यात रुद्रैः शूलवरायुधैः विकृतास्यैः करालास्यैर्ग्वमदह्निभिरास्यतः दशहस्तैश्चतकरैः सहस्रभुजसंयुतैः दशपादैर्दशग्रीवैः त्रिनेत्रैरुग्रमूर्तिभिः अन्तरिक्षचराये च ये च भूमिचरा स्मृताः रुद्राध्याये स्मृता रुद्रा तैः सर्वैश्च समावृतः रुद्राणीकोटिसहितो भद्रकाल्यादिमातृभिः नानाशक्तिसमाविष्ट डामर्यादिगणावृतः वीरभद्रादिसहितो रुद्रो राजन् विराजते मुण्डबालाधरो नाग वलयो नागकन्धरः व्याघ्रचर्मपरिधानो गजचर्मोत्तरीयकः चिताभस्मानुलिप्ताङ्गः प्रमाथादिगणावृतः निनदण्डमरुध्वान्तेर्बधिरीकृतदिङ्मुखः अट्टहासास्फाटशब्दैः सन्त्रासितनभस्तलः भूतसङ्घसमाविष्टो भूताभासे महेश्वरः ईशानधिकृतिः सोऽयम् नाम्ना चेशान एव च। व्यास उवाच पुष्परागमयादग्रे कुङ्कुमारुणविग्रहः पद्मरागमयः सालो मध्ये भूश्चैव तादृशी दशयोजनवान् दैर्घ्ये गोपुरद्वारसंयुतः तन्मणिस्तम्भसंयुक्ता मण्टपाश्च दशो नृप मध्ये भुवि समासीना चतुश्चष्टिमिताः कलाः नानायुधधरा वीरा रत्नभूषणभूषिताः प्रत्येकलोकस्तासां तु तत्तल्लोकस्य नायकाः समन्तात्पद्मरागस्य परिवार्यस्थिताः सदा स्वस्वलोकजनैर्जुष्टाः स्वस्ववाहनहेतिभिः तासां नामानि वक्ष्यामि शृणुत्वं जनमेजय पिङ्गलाक्षी विशालाक्षी समृद्धिर्वृद्धिरेव च
श्रद्धा स्वाहा स्वधाभिख्या माया संज्ञा वसुन्धरा त्रिलोकधात्री सावित्री गायत्री त्रिदशेश्वरी सुरूपा बहुरूपा च स्कन्दमाताच्युतप्रिया विमला चामला तद्वत् अरुणी पुनरारुणी प्रकृतिर्विकृतिः सृष्टिः स्थितिः संहृतिरेव च सन्ध्या माता सती हंसी मर्दिका वज्रिका परा देवमाता भगवती देवकी कमलासना त्रिमुखी सप्तमुख्यन्या सुरासुरविमर्दिनी लम्बोष्ठी चोर्ध्वकेशी च बहुशीर्षा वृकोदरी रथरेखा क्वया पश्चात् शशिरेखा तथा परा गगनवेगा पवन वेगा चैव ततः परम् अग्रे भुवनपाला स्यात् तत्पश्चान्मदनातुरा अनङ्गानङ्गमथना तथैव अनङ्गमेखला अनङ्गकुसुमा पश्चात् विश्वरूपासुरातिका क्षयङ्करी भवेच्छक्ति रक्षोभ्या च ततः परम् सत्यवादिन्यथ प्रोक्त बहुरूपा शुचिव्रता उदाराख्या च वागीशी चतुष्षष्टिमिता स्मृताः ज्वलज्जिह्वाननाः सर्वा वमन्तो वह्निमुल्बणम् जलम् पिबामः सकलम् संहरामो विभावसुम् पवनम् स्तम्भयामोऽद्य भक्षयामोऽखिलम् जगत् इति वाचम् सङ्गिरन्ते क्रोधसंरक्तलोचनाः चापबाणधराः सर्वा युद्धायैवोत्सुकाः सदा दंष्ट्राकटकटारावैर्बधिरीकृतदिङ्मुखाः पिङ्गोर्ध्वकेश्यः सम्प्रोक्ता चापबाणकराः सदा चताक्षौहिणिका सेना एकैकस्याः प्रकीर्तिता एकैकशक्तेः सामर्थ्यम् लक्षब्रह्माण्डनाशने चताक्षौहिणिका सेना तादृशी नृपसत्तमा किम् न कुर्याज्जगत्यस्मिन् न शक्यम् वक्तुमेव तत् सर्वापि युद्धसामग्रे तस्मिन् साले स्थिता मुने रथानाम् गणना नास्ति हयानाम् करिणाम् तथा शस्त्राणाम् गणना तद्वत् गणानाम् गणना तथा पद्मरागमयादग्रे गोमेधमणिनिर्मितः 10 योजनदैर्घ्येण प्राकारो वर्तते महान् भास्वज्ञप्रसूनाभो मध्यभूस्तस्य तादृशी गोमेधकल्पितान्येव तद्वासि सदनानि च पक्षिणस्तम्भवर्याश्च वृक्षावाप्यः सरांसि च गोमेधकल्पिता एव कुङ्कुमारुणविग्रहाः तन्मध्यस्था महादेव्यो 32 स्मृताः नानाशस्त्रप्रहरणा गोमेधमणिभूषिताः प्रत्येकलोकवासिन्यः परिवार्यसमन्ततः गोमेधसाले सन्नद्धा पिशाचवदना नृप स्वर्लोकवासभिर्नित्यम् पूजिताश्चक्रबाहवः क्रोधरक्ते क्षणाभिन्धि पचच्छिन्धि दहेति च वदन्ति सततम् वाचम् युद्धोत्सुकहृदन्तराः एकैकस्या महाशक्ते 10 क्षौहिणिका मत सेना तत्राप्येकशक्तिर्लक्षब्रह्माण्डनाशिनी तादृशीनाम् महासेना वर्जनीया कथम् नृप रथानाम् नैव गणना वाहनानाम् तथैव च सर्वयुद्धसमारम्भ तत्र देव्या विराजते तासाम् नामानि वक्ष्यामि पापनाशकराणि च विद्या ह्रीपुष्टयः प्रज्ञा सिनीबाली कुहुस्तथा रुद्रा वीर्या प्रभानन्दा पोषिणी बुद्धिदा शुभा कालरात्रिर्महारात्रिर्भद्रकाली कपर्दिनी विकृतिर्दण्डमुण्डिन्यौ सेन्दुखण्डा शिखण्डिनी निशुम्भशुम्भमथिनी महिषासुरमर्दिनी
ఇంద్రాణి చైవ రుద్రాణి శంకరార్థశరీరిణి నారీ నారాయణీ చైవ త్రిశూలిన్యపి పాలిని అంబికాహ్లాదిని పశ్చాత్ ఇత్యేవం శక్తయః స్మృతాః యజ్యేతాః కుపితా దేవ్యస్తదా బ్రహ్మాండనాశనం పరాజయో న చైతాసాం కదాచిత్ క్వచిదస్తి గోమేదకమయాదగ్రే సద్వజ్రమణి నిర్మితః దశయోజన తుంగోసౌ గోపురద్వార సంయుతః కపాటశృంఖలాబద్ధో నవవృక్షసముజ్వలః సారస్తన్మధ్య భూమ్యాది సర్వం హీరమయం స్మృతం గృహాణి వీథయో రథ్య మహామార్గాంగణాని చ వృక్షాలవాలతరవః సారంగా అపి తాదృశాః దీర్ఘికాశ్రేణ యో వాప్యస్తటాకాః కూపసంయుతాః తత్ర శ్రీభువనేశ్వర్య వసంతి పరిచారికాః ఏకైకారక్షదాసీభిః సేవితా మదగర్వితాః తాళవృంతధరాః కాశ్చిత్ చషకాఢ్యకరాంబుజాః కాశ్చిత్ తాంబూలపాత్రాణి ధారయంత్యోతిగర్వితాః కాశ్చిత్ తచ్ఛత్రధారిణ్యశ్చామరాణాం విధారికాః నానావస్త్రధరాః కాశ్చిత్ పుష్పకరాంబుజాః నానాదర్పకరాః కాశ్చిత్ కుంకుమలేపనం ధారయంత్యః కజ్జలం చ సింధూరచషకం పరాః కాశ్చిత్ చిత్రక నిర్మాత్య పాదసంవాహనే రతాః కాశ్చిత్తు భూషాకారిణ్యో నానాభూషాధరాః పరాః పుష్పభూషణ నిర్మాత్య పుష్పశృంగారకారికాః నానావిలాసచతురా బహ్వ్య ఏవ విధాం పరాః నిబద్ధపరిధానీయ యువత్యః సకలా అపి దేవీ కృపాలేశవశ తుచ్చీకృతజగత్రయాః ఏతాదూత్యస్మృతా దేవ్యః శృంగారమదగర్వితాః తాసాం నామాని వక్ష్యామి శృణు మే నృపసత్తమా అనంగరూపా ప్రథమా ప్యనంగమదనా పరా తృతీయా తు తతః ప్రోక్త సుందరీ మదనాతురా తతో భువన వేగాస్య తథా భువనపాలికా స్యాత్ సర్వశిశిరానంగ వేదనానంగమేఖలా విద్యుద్ధామ సమానాంగ్యః వణత్కాంచీ గుణాన్వితాః రణన్మంజీరచరణ బహిరంతరితస్తతః ధావమానాస్తు శోభంతే సర్వా విద్యుల్లతోపమాః కుశలాః సర్వకార్యేషు వేత్రహస్తాః సమంతతః అష్టదిక్షు తథైతాసాం ప్రాకారాః బహిరేవ చ సదనాని విరాజంతే నానావాహనహేతిభిః వజ్రసాలాదగ్రభాగే సాలో వైడూర్య నిర్మితః దశయోజన తుంగోసో గోపురద్వారభూషితః వైడూర్యభూమిః సర్వాపి గృహాణి వివిధాని చ వీథ్యో రథ్యా మహామార్గాః సర్వే వైడూర్య నిర్మితాః వాపీకూపతటాకాశ్చ స్రవంతీనాం తటాని చ వాలుకా చైవ సర్వాపి వైడూర్యమణి నిర్మితా తత్రాష్టదిక్షు పరితో బ్రాహ్మ్యాదీనాం చ మండలం నిజైర్గుణైః పరివృతం ఢాచతే నృపసత్తమా ప్రతిబ్రహ్మాండమాతॄణాం తాః సమిష్టయ ఈరితాః బ్రాహ్మీ మాహేశ్వరీ చైవ కౌమారీ వైష్ణవీ తథా వారాహీ చ తథేంద్రాణి చాముండా సప్తమాతరః అష్టమీ తు మహాలక్ష్మీర్నామ్నా ప్రోక్తాస్తు మాతరః బ్రహ్మరుద్రాదిదేవానాం సమాకారాస్తు తాః స్మృతాః జగత్కల్యాణకారిణ్యః స్వస్వసేనా సమావృతాః తత్సాలస్య చతుర్ధ్వాక్షు వాహనాని మహేషితుః సజ్జాని నృపతే సంతి సాలంకారాని నిత్యశః దంతినః కోటిశోభాః కోటిశశ్చిపికాస్తథా హంసా సింహాశ్చ గరుడ
मयूरा वृषभास्तथा तैर्युक्तास्यन्दनास्तद्वत् कोटिशो नृपनन्दन पाष्टिग्राहसमायुक्ता ध्वजैराकाशचुम्बिनः कोटिशस्तु विमानानि नानाचिह्नान्वितानि च नानावादित्रयुक्तानि महाध्वजयुतानि च वैडूर्यमणिसालस्याप्यग्रे सालः परस्मृतः दशयोजनतुङ्गोऽसादिन्द्रनीलाश्मनिर्मितः तन्मध्यभूस्तथा वीथ्यो महामार्गा गृहाणि च वापीकूपतडागाश्च सर्वे तन्मनिर्मिताः तत्र पद्मम् तु सम्प्रोक्तम् बहुयोजनविस्तृतम् षोडशारम् दीप्यमानम् सुदर्शनमिवापरम् तत्र षोडशशक्तीनाम् स्थानानि विविधानि च सर्वोपस्करयुक्तानि समृद्धानि वसन्ति तासाम् नामानि वक्ष्यामि शृणु मे नृपसत्तमा कराली विकराली च तथोमा च सरस्वती श्रीदुर्गोषा तथा लक्ष्मीः श्रुतिश्चैव स्मृतिर्धृतिः श्रद्धा मेधामतिः कान्तिर् आर्या षोडशशक्तयः नीलचीमूलसङ्काशाः करवालकराम्बुजाः समाखेटकधारिण्यो युद्धोपक्रान्तमानसाः सेनान्यः सकला एताः श्रीदेव्या जगदीशितुः प्रतिब्रह्माण्डसंस्थानाम् शक्तीनाम् नायिका स्मृताः ब्रह्माण्डक्षोभकारिण्यो देवी शक्त्युपबृंहिताः नानारथसमारूढा नानाशक्तिभिरन्विताः एतत्पराक्रमम् वक्तुम् सहस्रास्योऽपि न क्षमः इन्द्रनीलमहासाला अग्रे तु बहुविस्तृतः मुक्ता प्राकार उदितो दशयोजनदैर्घ्यवान् मध्यभूः पूर्ववत् प्रोक्ता तन्मध्येष्टतलाम्बुजम् मुक्तामणिगणाकीर्णम् विस्तृतम् तु सकेसरम् तत्र देवी समाकारा देव्यायुधधरास्तदा सम्प्रोक्ता अष्टमन्त्रिण्यो जगद्वार्ता प्रबोधिकाः देवी समानभोगास्ता इङ्गितज्ञास्तु पण्डिताः कुशलाः सर्वकार्येषु स्वामिकार्यपरायणाः देव्यभिप्रायबोध्यस्ता चतुरा अतिसुन्दराः नानाशक्तिसमायुक्ताः प्रतिब्रह्माण्डवर्तिनाम् प्राणिनाम् ताः समाचारम् ज्ञानशक्त्या वदन्ति च तासाम् नामानि वक्ष्यामि मत्तः शृणु नृपोत्तमा अनङ्गकुसुमा प्रोक्ता ह्यनङ्गकुसुमातुरा अनङ्गमदना तद्वदनङ्गमदनातुरा भुवनपाला गगनवेगा चैव ततः परम् शशिरेखा च गगनरेखा चैव ततः परम् पाशाङ्कुशवराभीति धरा अरुणविग्रहाः विश्वसम्बन्धिनीम् वार्ताम् बोधयन्ति प्रतिक्षणम् मुक्तासारादग्रभागे महामारकतोपरः सालोत्तमः समुद्दिष्टो दशयोजनदैर्घ्यवान् नानासौभाग्यसंयुक्तो नानाभोगसमन्वितः मध्यभूस्तादृशी प्रोक्ता सदनानि तथैव च षट्कोणमत्र विस्तीर्णम् कोणस्था देवता शृणु पूर्वकोणे चतुर्वक्त्रो गायत्री सहितो विधिः कुण्डिकाक्षगुणाभीति दण्डायुधधरः परः ददायुधधरा देवी गायत्री वरदेवता वेदाः सर्वे मूर्तिमन्तः शास्त्राणि विविधानि च स्मृतयश्च पुराणानि मूर्तिमन्ति वसन्ति ये ब्रह्मविग्रहाः सन्ति गायत्री विग्रहाश्च ये व्याहृतीनाम् विग्रहाश्च ते नित्यम् तत्र सन्ति रक्षः कोणे शङ्खचक्र गदाम्बुजकराम्बुजाः सावित्री वर्तते तत्र महाविष्णुश्च तादृशः ये विष्णुविग्रहाः सन्ति मत्स्यकूर्मादयोऽखिलाः सावित्री विग्रहा ये च ते सर्वे तत्र सन्ति वायुकोणे परश्वक्ष मालाभयपरान्वितः महारुद्रो वर्ततेऽत्र सरस्वत्यपि तादृशी
ये ये तु रुद्रभेदास्युः दक्षिणास्यादयो नृप गौरीभेदाश्च ये सर्वे ते तत्र निवसन्ति चतुष्षष्ट्यागमा ये चान्येऽप्यागमा स्मृताः ते सर्वे मूर्तिमन्तश्च तत्र वै निवसन्ति अग्निकोणे रत्नकुम्भम् तथा मणिकरण्डकम् दधानो निजहस्ताभ्याम् कुबेरो धननायकः नानावीथी समायुक्तो महालक्ष्मी समन्वितः देव्या निधिपतिस्त्वास्ते स्वगणैः परिवेष्टितः वारुणे तु महाकोणे मदनो रतिसंयुतः पाशाङ्कुशधनुर्बाणधरो नित्यम् विराजते शृङ्गारमूर्तिमन्तस्तु तत्र सन्निहितास्तदा ईशानकोणे विघ्नेशो नित्यम् पुष्ट्यसमन्वितः पाशाङ्कुशधरो वीरो विघ्नहर्ता विराजते विभूतयो गणेशस्य यायाः सन्ति नृपोत्तमा ताः सर्वा निवसन्त्यत्र महेश्वर्यसमन्विताः प्रतिब्रह्माण्ड संस्थानाम् ब्रह्मादीनाम् समष्टयः एते ब्रह्मादयः प्रोक्ताः सेवन्ते जगदीश्वरे महामारकदस्याग्रे शतयोजनतेऽध्यवान् प्रवालचालोऽस्त्यपरः कुङ्कुमारुणविग्रहः मध्यभूस्तादृशी प्रोक्ता सदतानि च पूर्ववत् तन्मध्ये पञ्चभूतानाम् स्वामिन्यः पञ्च सन्ति च हृल्लेखा गगना रक्त चतुर्थी तु करालिका महोच्छुष्मा पञ्चमी च पञ्चभूतसमप्रभाः पाशाङ्कुशवराभीति धारिण्योमितभूषणाः देवी समानवेषाढ्या नवयौवनगर्विताः प्रवालशालादग्रे तु नवरत्नविनिर्मितः बहुयोजनविस्तीर्णो महाशालोऽस्ति भूमिप तत्र चाम्नाय देवीनाम् सदनानि बहून्यपि नवरत्नमयान्येव तडागाश्च सरांसि च श्रीदेव्या एव तारास्युः ते तत्र निवसन्ति महाविद्या महाभेदा सन्ति तत्रैव भूमिप निजाभरणदेवेभिर्निजभूषणवाहनैः सर्वदेव्यो विराजन्ते कोटिसूर्यसमप्रभाः सप्तकोटिमहामन्त्र देवताः सन्ति तत्र हि नवरत्नमयादग्रे चिन्तामणिगृहम् महत् तत्रत्यं वस्तु मात्रं तु चिन्तामणिविनिर्मितम् सूर्योद्गारोपलैस्तद्वच्छन्द्रोद्गारोपलैस्तथा विद्युत्प्रभोपलैस्तम्भाः कल्पितास्तु सहस्रशः येषाम् प्रभाभिरन्तस्थः वस्तु किञ्चिन्न दृश्यते। व्यास उवाच तदेव देवी सदनम् मध्यभागे विराजते सहस्रस्तंभ संयुक्ता चत्वारस्तेषु मण्टपाः शृङ्गारमण्टपश्चैको मुक्तिमण्टप एव च ज्ञानमण्टपसंज्ञस्तु तृतीयः परिकीर्तितः एकान्तमण्टपश्चैव चतुर्थः परिकीर्तितः नानावितानसंयुक्ता नानाधूपैस्तु धूपिताः कोटिसूर्यसमाः कान्त्या भ्राजन्ते मण्टपाश्चुभाः तन्मण्टपानाम् परितः काश्मीरवनिका स्मृता मल्लिका कुन्दवनिका यत्र पुष्पलता स्थिताः असङ्ख्याता मृगमतैः पूरितास्तत्स्रवा नृपा महापद्माटवी तद्वत् रत्नसोपाननिर्मिता सुधारसेन सम्पूर्णा गञ्जन्मत्तमधुव्रता हंसकारण्डवाकीर्णा गन्धपूरितदिक्तटा पनिकानाम् सुगन्धैस्तु मणिद्वीपम् सुवासितम् शृङ्गारमण्टपे देव्यो गायन्ति विविधैः स्वरैः सभासदो देववरा मध्ये श्रीजगदम्बिका मुक्तिमण्टपमध्ये तु मोचयत्यनिशम् शिव ज्ञानोपदेशम् कुरुते तृतीये नृपमण्टपे चतुर्थे मण्टपे चैव जगद्रक्षा विचिन्तनम् मन्त्रिणी सहिता नित्यम् करोति जगदम्बिका
चिन्तामणिगृहे राजन् शक्तितत्त्वात्मकैः परैः सोपानैर्दशभिर्युक्तो मञ्चकोऽप्यधिराजते ब्रह्म विष्णुश्च रुद्रश्च ईश्वरश्च सदाशिवः एते पञ्चखुराः प्रोक्ताः फलकस्तु सदाशिवः तस्योपरि महादेव भुवनेशो विराजते या देवी निजलीलार्थम् द्विधा भूता बभूवः सृष्ट्यादौ तु स एवायम् तदर्धाङ्गो महेश्वरः कन्दर्पदर्पनाचोद्यत् कोटिकन्दर्पसुन्दरः पञ्चवक्त्रस्त्रिनेत्रश्च मणिभूषणभूषितः हरिणाभीतिवरशून् वरम् च निजबाहुभिः दधानश्चोडशाब्दोऽसौ देवः सर्वेश्वरो महान् कोटिसूर्यप्रतीकाशश्चन्द्रकोटिसुशीतलः शुद्धस्फटिकसङ्काशस्त्रिनेत्रश्चीतलद्युतिः वामाङ्के सन्निषण्णास्य देवी श्रीभुवनेश्वरी नवरत्नगणाकीर्ण काञ्चीधाम विराजिता तप्तकाञ्चन सन्नद्ध वैडूर्याङ्गदभूषणा कनश्रीचक्रतातङ्क विटङ्कवदनाम्बुजा ललाटकान्ति विभव विजित्यार्धसुधाकरा बिम्बकान्तितिरस्कारि रदनच्छर विराजिता लसत्कुङ्कुमकस्तूरी तेलकोद्भासितानना दिव्यचूडामणिस्फार चञ्चन्द्रक सूर्यक उद्यत्कान्तिसमस्वच्छ नासाभरणभासुरा चिन्ताकलम्बितस्वच्छ मुक्तागुच्छविराजिता पाटीलपङ्ककर्पूर कुङ्कुमालङ्कृतस्तनी विचित्रविविधाकल्प कम्बुसङ्काशकन्धर दाडिमीफलबीजाभ दन्तपङ्क्तिविराजिता अनर्घ्यरत्नघ्रटित मुकुटाञ्चितमस्तक मत्तालिमाला विलसदलकाढ्यमुखाम्बुजा कलङ्ककार्य निर्मुक्त चरच्चन्द्रनिभानन जाह्नवी सलिलावर्त शोभिर्नाभिविभूषित माणिक्यशतलाबद्ध मुद्रिकाङ्गुलिभूषित पुण्डरीकदलाकार नयनत्रय सुन्दरी कल्पिताच्च महाराग पद्मरागोज्ज्वल प्रभा रत्नकिङ्किणिकायुक्त रत्नकङ्कणशोभित मणिमुक्ता सरापार लसत्पदकसन्ततिः रत्नाङ्गुलिप्रवितत प्रभाजाललसत्करा कंसुकी गुम्भितापार नानारत्नततिद्युतिः मल्लिकामोदधम्मिल्ल मल्लिकाभिसरावृता सुवृत्तविपिनोत्तुङ्ग कुचभारालसा शिवा वरपाशाङ्कुशाभीति लसद्बाहुचतुष्टया सर्वशृङ्गारवेशाढ्या सुकुमाराङ्गवल्लरी सौन्दर्यधारा सर्वस्वा निर्व्याजकरुणामयी निजसंलापमाधुर्य विनिर्भर्सितकच्छपि कोटिकोटिरवीन्दूनाम् कान्तिं या बिभ्रती परा नानासखीभिर्दासीभिः तथा देवाङ्गनादिभिः सर्वाभिर्देवताभिस्तु समन्तात् परिवेष्टिता इच्छाशक्त्या ज्ञानशक्त्या क्रियाशक्त्या समन्विता लज्जा तुष्टिस्तथा पुष्टिः कीर्तिः कान्तिः क्षमादया बुद्धिर्मेधा स्मृतिर्लक्ष्मीर्मूर्तिमत्योऽङ्गना स्मृताः जया च विजया चैव व्यचिता च पराजिता नित्या विलासिनी दोर्ध्री अघोरा मङ्गलानव पीठशक्तय एतास्तु सेवन्ते यां पराम्बिकाम् यस्यास्तु पार्श्वभागेस्तो निधीतौ शङ्खपद्मकौ नवरत्नवहा नद्यस्तथा वै काञ्चनस्रवाः सप्तधातुवः नद्यो निधिभ्यां तु विनिर्गताः सुधा सिन्ध्वन्तगामिन्यः ताः सर्वा नृपसत्तम सा देवी भुवनेशानि
तद्वामाङ्के विराजते सर्वेशत्वं महेशस्य यत्सङ्गादेव नान्यथा चिन्तामणिगृहस्यास्य प्रमाणं शृणु भूमिप सहस्रयोजनायामं महान्तस्तप्रचक्षते तदुत्तरे महाशालाः पूर्वस्माद्विगुणाः स्मृताः अन्तरिक्षगतं त्वेतं निराधारं विराजते संकोचश्च विकासश्च जायतेऽस्य निरन्तरम् पटवत्कार्यवशतः प्रलये सर्जने तथा शालानां चैव सर्वेषां सर्वकान्तिपरावधि चिन्तामणिगृहं प्रोक्तं यत्र देवी महोमयी ये ये उपासकाः सन्ति प्रतिब्रह्माण्डवर्तिनः देवेषु नागलोकेषु मनुष्येष्वितरेषु च श्रीदेव्यास्ते च सर्वेऽपि व्रजन्त्यत्रैव भूमिप देवी क्षेत्रे ये त्यजन्ति प्राणान् देव्यर्चने रताः ते सर्वे यान्ति तत्रैव यत्र देवी महोत्सवा घृतकुल्या दुग्धकुल्या दधिकुल्या मधुस्रवाः स्यन्दन्ति सरितः सर्वस्तथा मृतवहाः पराः द्राक्षारसवहाः काश्चित् जम्बूरसवहाः पराः आम्रेक्षुरसवाहिन्यो सद्यस्तास्तु सहस्रशः मनोरथफला वृक्षा वाप्यः कूपास्तथैव च यथेष्टफानफलता नन्यूनं किञ्चिदस्ति न रोगफलितं वापि जरा वापि कदाचन न चिन्ता न च मात्सर्यं कामक्रोधादिकं तथा सर्वे युवानः सस्त्रीकाः सहस्रादित्यवर्चसः भजन्ति सततं देवीं तत्र श्रीभुवनेश्वरीं केचित् सलोकतापन्नाः केचित् सामीप्यताङ्गताः स्वरूपतागताः केचित् साष्टिताञ्च परे गताः यायास्तु देवतास्तत्र प्रतिब्रह्माण्डवर्तिनाम् समष्टयस्थितास्तास्तु सेवन्ते जगदीश्वरीम् सप्तकोटिमहामन्त्र मूर्तिमन्त उपासते महाविद्याश्च सकलाः साम्यावस्थात्मिकां शिवां कारणब्रह्मरूपां तां मायाशबलविग्रहाम् इत्थं राजन्मया प्रोक्तं मणिद्वीपं महत्तरं न सूर्यचन्द्रौ नो विद्युत् कोटयोऽग्निस्तथैव च एतस्य भासा कोट्यंशेनापि ते समाः क्वचिद्विद्रुमसङ्काशं क्वचिन्मरकतच्छवि विद्युद्भानुसमच्छायं मध्यसूर्यसमं क्वचित् विद्युत्कोटिमहाधारा सारकान्तिततं क्वचित् क्वचित् सिन्दूरनीलेन्द्रं माणिक्यसदृशच्छवि हीरसारमहागर्भ धगद्धगितदिक्तटं कान्त्यादावानलसमं तप्तकाञ्चनसन्निभं क्वचिच्चन्द्रोपलोद्गारं सूर्योद्गारं च कुत्रचित् रत्नशृङ्गसमायुक्तं रत्नप्राकारगोपुरं रत्नपत्रैरत्नफलैर्वृक्षैश्च परिमण्डितम् नृत्यन्मयूरसङ्घैश्च कपोतरणितोज्ज्वलम् कोकिलाकाकलीलापैः शुकलापैश्च शोभितम् सुरम्यरमणीयाम्बु लक्षावधिसरोवृतम् तन्मध्यभागविलस द्विगचद्रत्नपङ्कजैः सुगन्धिभिः समं तात्तु वासितं शतयोजनम् मन्दमारुतसम्भिन्न चलद्रुमसमाकुलम् चिन्तामणिसमूहानाम् ज्योतिषा वितताम्बरम् रत्नप्रभाभिरभितो धगद्धगितदिक्तटम् वृक्षव्रातमहागन्ध वातव्रातस्फूरितम् धूपधूपायितम् राजन् मणिद्वीपायुतोज्ज्वलम् मणिजालकसच्छिद्र तरलोदरकान्तिभिः दिङ्मोहजनकम् चैतत् दर्पणोदरसंयुतम् ऐश्वर्यस्य समग्रस्य शृङ्गारस्याखिलस्य च सर्वज्ञतायाः सर्वाया तेजसश्चाखिलस्य च पराक्रमस्य सर्वस्य सर्वोत्तमगुणस्य च
सकलायातयायाश्च समाप्तिरिह भूपते राज्ञ आनन्दमारभ्य ब्रह्मलोकान्तभूमिषु आनन्दाये स्थिताः सर्वे ते त्रेवान्तर्भवन्ति इति ते वर्णितं राजन् मणिद्वीपं महत्तरम् महादेव्याः परं स्थानं सर्वलोकोत्तमोत्तमम् एतस्य स्मरणात् सद्यः सर्वपापं विनश्यति प्राणोत्क्रमणसन्धौ तु स्मृत्वा तत्रैव गच्छति अध्याय पञ्चकं त्वेतत् पठे नित्यं समाहितः भूतप्रेतपिशाचादि बाधा तत्र भवेन्न हि नवीनगृहनिर्माणे वास्तुयागे तथैव च पठितव्यं प्रयत्नेन कल्याणं तेन जायते यदक्षर पदभ्रष्टं मात्राहीनं तु यद्भवेत् तत्सर्वं क्षम्यतां देवी प्रसीद परमेश्वरी।